नमस्कारः मित्राणि। वयं सर्वे अस्माकं नित्यजीवने बहूनि सुभाषितानि शृण्वन्तः स्मः। सुभाषितानि लोकानुभवसारयुक्ताः श्लोकाः। एते श्लोकाः मानवजीवनस्य समुन्नतये बुद्धिविकासाय च प्रभवन्ति। अद्य वयं केचन सुभाषितग्रन्थानां नामानि, तेषां ग्रन्थानां कर्तॄणां कवीनां नामानि च ज्ञास्यामः। उपदेशसाहस्री श्रीमद् आदिशङ्कराचार्यः, सुभाषितत्रिशती भर्तृहरिः, सूक्तिमुक्तावली राजशेखरः, सदुक्तिकरणामृतं श्रीधरदासः, शार्ङ्गधरपद्धतिः शार्ङ्गधरः, सुभाषितसुधानिधिः सायणमाधवः, सुभाषितनीवी वेदान्तदेशिकः, सुभाषितसुरद्रुमः बसवभूपालः, पद्यवेणी वेणीदत्तः, सूक्तिसौन्दर्यं सुन्दरदेवः, सूक्तिरत्नाकरः सूर्यकाळिङ्गार्यः, सुभाषितवली वल्लभदेवः, सुभाषितरत्नकोशः विद्याकरः, चाणक्यनीतिः चाणक्यः, पद्यरचना लक्ष्मणभट्टः, सुभाषितरत्नभाण्डागारं काशीनाथशर्मा। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।